हरि ओम नमः सर्वेभ्यः अद्य व्याकरण शास्त्र प्रवेश कक्षायाः षोडशं दिनं तत्र अत्संधि प्रकरणं इति प्रथमं प्रकरणं तत्र इमानि एव सूत्राणि तत्र भवन्ति तत्र अत्संधि सूत्राणि सप्तदश सूत्राणि सन्ति पुनः तत्र संज्ञा सूत्राणि चतुर्दश सूत्राणि सन्ति तेन तत्र तैः सूत्रैः नवसंज्ञाः तत्र विहिताः भवन्ति पुनः आदेश सूत्रम् एकं वयं पठिष्यामः पुनः परिभाषा सूत्राणि नव सन्ति पुनः इतर सूत्राणि अष्ट सन्ति तद्वतेव अत्र इतर सूत्राणि इति चेत् तत्र विधिसूत्राणि एव एतानि अपि भवन्ति परन्तु अत्संधि सूत्राणि सप्तदश तत्र तत्सम्बन्ध अन्यानि विधिसूत्राणि इतर सूत्राणि इत्यत्र मया स्वीकृतम् तत्र अष्टसूत्राणि इतरसूत्राणि भवन्ति तत्र साक्षात् अत्संधि कार्याणि न बोधितानि इति न बोधितानि अत्र परन्तु तत्र भिन्नभिन्नकार्याणि तत्र भवन्ति परन्तु अत्संधि प्रकरणे एतेषां सूत्राणाम् अध्ययनं भवति अतः इतरसूत्राणि इति वयं मया तत्र स्वीकृतम् अतः सप्तदशसूत्राणि चतुर्दश नव अष्ट अनन्तरम् एकम् आहत्य उपपञ्चाशत् सूत्राणि तत्र भवन्ति अग्रिमप्रकरणे सो देल् बि टोटल् आफ़् क्लोस् टु 50 सूत्रम्स् यथा पूर्वतनप्रकरणे अस्माभिः नूतनानि सूत्राणि नो चेत् प्रकरणे अविद्यमानानि सूत्राणि अपि वयम् एकं पठितवन्तः तत्र उपदेशे अजननासिकन इति पूर्वस्मिन् प्रकरणे तत् सूत्रं न आसीत् परन्तु तथापि तद् ज्ञानम् आवश्यकम् इति कारणेन तत्र अधीतवन्तः तद्वदेव अत्रापि कानिचन सूत्राणि अधिकं वयं पठिष्यामः अस्मिन्नपि प्रकरणे आहत्य यु विल् गेट् 50 प्लस् आर् मैनस् 2 सूत्रम् ऐ थिङ्क् 50 to 53 सूत्रम्स् विल् बि स्टडिङ्ग् इन् दिस् प्रकरणम् अत्र अस्मिन् प्रकरणे मुख्यानि विधिसूत्राणि इति चेत् तत्र सप्तदशसूत्राणि एव मुख्यानि सूत्राणि हत्सन्धिविधायकसूत्राणि भवन्ति तत्र हत्सन्धिसूत्राणि तथा प्रकृतिभावसूत्राणि एवं सप्तदशसूत्राणि एव परन्तु तत्र उपसूत्राणि अन्यानि सूत्राणि संज्ञासूत्राणि भवन्ति परिभाषासूत्राणि इतरसूत्राणि अपि भवन्ति तत्र तत्र एतेषां सूत्राणां ज्ञानेन एव तत्र हत्सन्धिसूत्राणाम् अपि अध्ययनं कर्तुं वयं शक्नुमः अस्तु तदेकं द्वितीयं अस्माभिः पठितं प्रथमं प्रकरणं संज्ञाप्रकरणं तत्र सर्वाणि संज्ञासूत्राणि अपि सन्ति वा इति चेत् तथा नास्ति तत्र माहेश्वरसूत्राणाम् अवगमनार्थं नो चेत् व्याकरणशास्त्रप्रवेशार्थं याः संज्ञाः छात्रैः अध्येतव्याः भवन्ति तेषामेव तत्र बोधः प्रथमे प्रकरणे कृतः वर्तते परन्तु अत्र सर्वेषु सामान्यतया सर्वेषु अन्येषु प्रकरणेषु अपि संज्ञासूत्राणि भवन्ति परिभाषासूत्राणि भवन्ति अतः अत्र किमर्थं पुनः संज्ञासूत्राणि भवन्ति इति वयं न पृच्छामः अत्र अस्मिन् प्रकरणे याः संज्ञाः आवश्यक्यः भवन्ति तासाम् अध्ययनम् अत्र अस्मिन् प्रकरणे अत्र क्रियते अतः अधेन् गुणः उपदेशे अचरणे अत्र पश्यन्तु उपदेशे अचरणनासिके इत् वस्तुतः लघुसिद्धान्तकौमुद्याम् अस्मिन्नेव प्रकरणे अस्ति परन्तु तत्सूत्रं वयं पूर्वमेव अधीतवन्तः पुनः वरन्रपरः इति वयम् अग्रे क्रमशः वयं पश्यामः आहत्य पश्यामश्चेत् तत्र सप्तदश एव सन्धिविधायकसूत्राणि इति वयम् अवगच्छामः तत्र पुनः सन्धिशः वयं पृथक् कुर्मः चेत् तत्र इमे सन्धयः अथवा इमे विभागाः भवन्ति यथा यन्सन्धिनिमित्तं तत्र एकं सूत्रम् इको यणचि अयादिसन्ध सन्ध्यर्थं तत्र सूत्रद्वयं एचो यवायवः वान्तो ये प्रत्यये पुनः गुणसन्धिनिमित्तं तत्र एकं सूत्रं वृद्धिसन्धिनिमित्तं त्रीणि सूत्राणि पुनः पररूपसन्धिनिमित्तं सूत्रद्वयं सवर्णदीर्घसन्धि तथा पूर्वरूपसन्धि तत्र पुनः एकैकसूत्रं पुनः प्रकृतिभावस्य पुनः तत्र षट् सूत्राणि आहत्य सप्तदशसूत्राणि एव अस्मिन् प्रकरणे वयं पठिष्यामः मुख्यतया पुनः अन्यानि सूत्राणि पञ्चाशत् सूत्राणि आहत्य भवन्ति वयं सर्वाणि अपि वयं पठिष्यामः अत्र एकवारं पठामः इको यणचि एचो यवायावः
वान्तो हि प्रत्यये आद्गुणः वृद्धिरेचि एधत्युत्सु उपसर्गाधृतिधातो एङि पररूपम् ओमाङ्गोश्च अकसवर्णे दीर्घः एङः पदान्तादति सर्वत्र विभाषागोः अवङ् स्फोटायनस्य इन्द्रे च पृथप्रगृह्या अचिनित्यम् इकोसवर्णे शाकल्यस्य ह्रस्वश्च हृत्यकः एवं सप्तदश सूत्राणि। इदानीं वयं प्रथमं सूत्रं वयम् अस्मिन् प्रकरणे वयं पश्यामः। एतत् सूत्रम् अस्ति संहितायामिति, परन्तु एतत् सूत्रं पूर्वस्याम् आवल्याम् एतत् सूत्रं नास्ति। अत्र एतत् सूत्रं लघुसिद्धान्तकौमुद्यां द्वितीये प्रकरणे नास्ति, तथापि एतत् सूत्रम् आवश्यकम् इति कारणेन मया अत्र स्वीकृतमस्ति। अतः संहितायाम् इति सूत्रं लघुसिद्धान्तकौमुद्यां नास्ति, ज्ञानम् आवश्यकम् इति कारणेन मया अत्र स्वीकृतम्। अत्र पश्यामश्चेत् संहितायाम् इति अधिकारसूत्रमस्ति, तत्र एकमेव पदं वर्तते संहितायाम् इति एकं पदम्, एकपदसूत्रम् एतत्। तत्र संहितायाम् इति सप्तमी एकवचनरूपं, कः अर्थः इति चेत् संहितायाः विषये इति तस्य अर्थः। अत्र अयं तु अधिकारः वर्तते, वयं पूर्वं जानीमः अधिकारसूत्रम् इति एकविधसूत्रं भवति, तत्र तेन सूत्रेण यद्यद् उच्यते तत्सर्वं सम्पूर्णं अधिकारं तत् कार्यं तद् सः विषयः वा व्याप्नोति इति वयं दृष्टवन्तः। अतः अयम् अधिकारः कियत्पर्यन्तं गच्छति इति चेत् पारस्करप्रभृतीनि च संज्ञायाम् इति एकं सूत्रं वर्तते, तावत्पर्यन्तम् अयम् अधिकारः भवति इति अर्थः। अतः संहितायाम् इत्यस्य संख्या अस्ति षष्ठाध्यायस्य प्रथमपादस्य द्विसप्ततिः सूत्रं, द्विसप्ततितमं सूत्रमिदं, तस्मादारभ्य एतावत्पर्यन्तं पारस्करप्रभृतिनि च संज्ञायाम् इत्यावत्पर्यन्तम् अयम् अधिकारः भवति इति अर्थः। तर्हि तत्र तावत्पर्यन्तम् अयम् अधिकारः व्याप्तः इति चेत् कः अर्थः इति चेत्, अत्र मध्ये विद्यमानानि यानि यानि सूत्राणि भवन्ति तत्र सर्वत्रापि संहितायाम् इति अनुवृत्तिः भवति इति अर्थः। अत्र संहितायाम् इति अनुवृत्ति, पूर्वं वयं दृष्टवन्तः यथा हलन्त्यम् इत्यत्र इत् इति अनुवृत्तिः भवति, उपदेशे इति अनुवृत्तिः भवति इति वयं दृष्टवन्तः। अनुवृत्तिः नाम का? पूर्वतनसूत्रात् कानिचन पदानि अत्र आनीय सम्पूर्णसूत्रार्थं वयम् अवगच्छामः। तत्र यदा यत्र यानि पदानि पूर्वतनसूत्रात् अत्र आनीयन्ते तादृशभावः अनुवृत्तिः इति वयं ज्ञातवन्तः। अतः अत्र संहितायाम् इति अधिकारं स्वीकुर्मश्चेत् तत्र यानि यानि सूत्राणि अस्मिन् अधिकारे भवन्ति तत्र सर्वत्रापि संहितायाम् इति पदम् अनुवर्त्यते इति ज्ञातव्यम्। इदानीं कः अर्थः इति वयं पश्यामः। अत्र संहितायाम् इति अधिकारः अत्र अष्टाध्याय्यां त्रिषु स्थलेषु, नो चेत् त्रयः संहितायाम् अधिकाराः सन्ति इति वयं जानीमः। प्रथमः अधिकारः अयं षष्ठाध्यायस्य प्रथमपादे संहितायाम् इति एकः अधिकारः। पुनः संहितायाम् इति द्वितीयं सूत्रमपि अस्ति, तत्सूत्रमपि संहितायाम् इति एकपदसूत्रमेव। तत्रापि तत्र पुनः षष्ठाध्यायस्य चतुर्थपादे तत्सूत्रं भवति, तत्रापि लघु संहितायाम् इति अधिकारः भवति। पुनः अष्टमाध्यायस्य द्वितीयपादे पुनः संहितायाम् इति अधिकारः आरभते। आहत्य त्रयः संहितायाम् अधिकाराः सन्ति, परन्तु तत्र अस्माभिः अस्मिन् प्रकरणे अधीयमानः अधिकारः प्रथमः अधिकारः। अतः प्रथमः अधिकारः संहितायाम् इति अनेन इत्यनेन सूत्रेण
षष्टम अध्यायस्य षष्टाध्यायस्य प्रथमपादे विद्यमानं विद्यमानः अधिकारः एव अस्माभिः अत्र अच्सन्ति प्रकरणे अधीयते इति ज्ञास्यामः. अतः तत्र किमर्थं तत्र अन्ययोः अधिकारयोः कः अर्थः इति वयम् अग्रे पश्यामः. परन्तु इदानीं प्रथमम् अधिकारं वयं पश्यामः. तत्र संहितायाम् इति अधिकारः, तत्र कानिचन अच्सन्ति सूत्राणि भवन्ति, तस्य अध्ययनम् अस्मिन् प्रकरणे करिष्यते. इदानीं कः अर्थः संहितायां? तत्र संहिता इति संज्ञा अस्ति शास्त्रे. तस्याः संज्ञायाः कः अर्थः इत्यपि वयं ज्ञातवन्तः यथा परः सन्निकर्षः संहिता इति. यत्र द्वयोः वर्णयोः मध्ये अर्धकालमात्राधिकव्यवधानशून्यत्वं भवति तत्र संहिता भवति. तत्र तादृशः भावः, तादृशसंहिता यत्र भवति तत्र अस्य अधिकारस्य कार्यं भवति इति अर्थः. अतः अस्मिन् अधिकारे कानिचन सूत्राणि सन्ति, तैः सूत्रैः कानिचन कार्याणि उक्तानि सन्ति. तानि कार्याणि कदा प्रवर्तन्ते इति चेत् यत्र संहिता भवति तत्र तानि कार्याणि भवन्ति इति अर्थः. तर्हि संहिता नाम का? परः सन्निकर्षः संहिता. अतः यत्र यत्र उभयोः वर्णयोः मध्ये विद्यमानं व्यवधानम् अर्धमात्रायाः न्यूनं दृश्यते तत्र तत्र अस्मिन् अधिकारे उक्तानि सूत्राणि प्रवर्तितुं शक्नुवन्ति इति तत्र अर्थः. अवगम्यते इति मन्ये. सो वेर् एवर् यु सी एनी टू लेटर्स् विच् आर् क्लोस्लि प्लेस्ड् एण्ड् द गेप् बिट्वीन् द लेटर्स् आर् लेस् देन् आफ् मात्रा इन् आल् दोस् प्लेसेस् वि केन् अप्लै द सूत्रास् प्रेसेण्ट् इन् दिस् अधिकारा. दट्स् द सिम्पलेस्ट् डेफिनेशन्. अतः संहितायाम् इत्यादि पदस्य अनुवृत्तिः सर्वत्र सूत्रे सर्वत्र अधिकारे पदस्य अनुवृत्तिः भवति. इदानीं कश्चन विषयः अस्ति. तर्हि कदा कदा संहिता भवितुम् अर्हति? सो कदा वर्णयोः मध्ये विद्यमानं व्यवधानम् अर्धमात्रायाः न्यूनं भवति अथवा न्यूनं भवितुम् अर्हति इति चेत् तत्र लघुकारिका अस्ति. अत्र संहितैकपदे नित्या नित्या धातूपसर्गयोः नित्या समासे वाक्ये तु सा विवक्षामपेक्षते. अत्र संहिता अत्र कुत्र संहिता भवितुम् अर्हति इति चेत् संहिता एकपदे नित्या यत्र यत्र वर्णाः यदि एकस्मिन्नेव पदे वर्णाः भवन्ति तत्र वर्णयोः मध्ये संहिता निश्चयं भवेत् इति आशयः. अतः एकपदे नित्या संहिता. पुनः धातूपसर्गयोः नित्या संहिता. यदा धातु उपसर्ग अनयोः योजनं यत्र भवति तत्र संहिता नित्या भवति. तद्वत्तेव समासे नित्या भवति. यत्र द्वयोः पदयोः मेलनं कृत्वा समस्तपदं निर्मामः तत्र संहिता नित्या भवति. वाक्ये तु सा विवक्षाम् अपेक्षते. यदा वाक्ये नाम पदयोः मध्ये वाक्ये विवक्षा भवति चेत् तत्र संहिता भवितुम् अर्हति, न भवितुमपि अर्हति इति तत्र अर्थः. उदाहरणं पश्यामः एकैकस्य. एकपदे नित्या तत्र कः अर्थः इति चेत् तत्र गम् इति धातुः, पुनः ता इति किञ्चन रूपं तत्र अग्रे भवति. तत्र गम् प्लस् ता इत्यत्र गन्ता इति रूपं भवति. तत्र मकारस्य नकारादेशः भवति. तत्र कथं भवति, तत्र प्रक्रिया का अस्ति, तत्र सन्धिनाम किम् इति वयं न पृच्छामः. तत्र गम् प्लस् ता गन्ता तत्र सन्धिः भवति. तत्र प्रवर्तमानः सन्धिः नित्यः, नो चेत्
किमर्थं नित्यः इति चेत् अत्र मकार तकारयोः मध्ये व्यवधानस्य कालः कः भवति अर्धमात्रा अर्धमात्रायाः न्यूनः भवति कथं न्यूनः भवति अत्र मकारः तकारः उभौ अपि वर्णौ एकस्मिन्नेव पदे वर्तेते अतः एकस्मिन्नेव पदे वर्तेते इति कारणेन तत्र संहिता नित्यं भवेत् यदि संहिता नित्यं भवेत् तर्हि संहिताधिकारे विद्यमानानि सूत्राणि तत्र कार्यं कुर्वन्ति नित्यं निश्चयेन तत्र कार्याणि कुर्वन्ति ततः सन्धिः तत्र प्रवर्तते अतः सन्धिकारणेन तत्र गन्ता इति रूपं भवति सो दिस् इस् अ वेरि क्रूशियल् सूत्रं द संहितायां बिकास् द संहिता ईस् मेण्डेटरि इन् एकपद and all the sutrams under samhita prakaranam will get in and it tries to do its job and when that happens the sandhi karyam happens and the final form is ganta so you can never say gamta like that you cannot say that it's always ganta and the sandhi is mandatory so this is very important where sandhi is essential and where it is optional or where it is not essential okay agrimam udaharanam pashyamaha dhatu upasargayoho अत्र उपसर्गः प्रति अनन्तरम् आगच्छति इति अत्र ऐ जस्ट् टेकन् आगच्छति आल् इस् आल्सो उपसर्ग अस्यूम् दट् आगच्छति इस् टुगेदर् सो हियर् आल्सो अत्रापि किं भवति प्रति आगच्छति इति न भवति अत्र धातुपसर्गयोः संहिता नित्या भवति सो आल्वेस् इकार अण्ड् आकार देर् ईस् अ संहिता बिट्वीन् दोस् टु वर्णास् So in that case, the sandhi karyam happens between them and then that yakara adesha comes, so it becomes pratyagachati. That's the final form. So there is no optional here. There is no option here like you can say like gam plus ta, gam ta and prati agachati. You cannot split and say. You should say it together. Pratyagachati is the right way. Probably we may use some prati agachati like as a beginner we may say that or as a teacher we may say for easy understanding of the students but actual usage is pratyagachati tadvateva agre samase tu nitya samhita atrapi ishvara plus ichha atrapi pashyamachat ishvarasya ichha iti vigraha vakyam tatra ishvara plus ichha tatra punaha ishvara ichha itiva rupam अत्रापि वयं बहुवारम् अस्माभिः उक्तं स्यात् यथा ईश्वर इच्छा इति वयं वदामः तथा न वक्तव्यं किमर्थं समासे संहिता नित्या भवति तेन तत्र सन्धिकार्यं नित्यं भवति अतः ईश्वर इच्छा इत्येव तत्र वक्तव्यम् इदानीम् अग्रे वाक्ये तु विवक्षाम् अपेक्षते अत्र वाक्यस्य उदाहरणं रामः गच्छति अत्र एव अस्माकं विकल्पः भवति यदि वयम् इच्छामः तर्हि तत्र संहितां कल्पयित्वा सन्धिकार्यं कृत्वा वाक्यं वक्तुं शक्नुमः नो चेत् अहं संहितां कर्तुं न इच्छामि संहितां विना तत्र साक्षात् प्रतिपदं पृथक् पृथक् अपि वक्तुं शक्नुमः यथा उदाहरणं रामः गच्छति इत्यत्र यदि वयं संहिताम् इच्छामः तर्हि विसर्गस्य उकारादेशः भवति पुनः अकारकारयोः पुनः तत्र ओकारादेशः अतः रामो गच्छति इति रूपं भवति यदि वयं सन्धिं कर्तुं न इच्छामः तर्हि तत्र रामः गच्छति इति रूपं भवति अतः रामो गच्छति रामः गच्छति तत्र रूपद्वयम् अथवा प्रयोगद्वयं द्रष्टुं शक्नुमः अन्यत्र सर्वत्र संहिता नित्या भवति So this is very important and many places we miss and we say like prati agachati or ishvara iccha and there are many such examples especially in the in the sandhi words or in the samasta padams we generally don't apply sandhi but actually it's a mistake grammatically we should always apply sandhi in the samasta padams and in the dhatu upasargas astu atra प्रश्नः अस्ति वा एनी क्वशन्स् सो फार्
my doubt is this usage of gach and gam, how are they related? What is the logic in that? No, that like, some places. No, that needs some vyakarana shastra jnana. So, but for now, you have to refer to the standard tables. There is no shortcut there. For lat lakara is gachati, for lat lakara is gamishyati. You have to go in that option. But there are rules and there are sutrams for that, but we are not getting to that actually now. So, we will. That comes under different part, is it? It's a different prakaranam, and we will study that in the Tingantha prakaranam later. Or in the not in Subanta, in Tingantha prakaranam, we will study that. Okay. Not in Sandhi prakaranam. You say gamishyati. Gantum shakyate, the different usage, when to use which? Yeah, that we will come to know later actually, in the Tingantha prakaranam we will come to know. But for now, as a beginner, you refer to the standard reference books and learn it actually. There is no shortcut there. Dhanyavada. Astu. Hari Om. Hari Om Mohan. Hari Om Mohan. Namaste. Namaste. This Ramaha Gacchati Vigalpena, we can take a... आमां शक्यते आम धन्यवाद धन्यवाद महोदय अत्र गम प्लस ता एकपते गंता अत्र समान उत्पत्ति स्थानं भवति खलु अतः एव वयम् वक्तुं शक्यते गम प्लस ता बिकम्स गंता इति तद्भवत्या तत्र सन्धि निमित्तं किं तत्र तत् किं सन्धिकार्यं तद्भवत्या अत्र उच्यमानं वर्तते परन्तु तद् अग्रे वयं पश्यामः अत्र कः विषयः चेत् यदि एकपदे वर्णाः भवन्ति तेषां मध्ये संहिता भवति यदि संहिता भवति चेत् तत्र सन्धिः सन्धिनिमित्तं किमपि भवति चेत् निश्चयं तत् सन्धिकार्यं तत्र भवति इति ज्ञातव्यं तत्र कः सन्धिः इति वयम् अग्रे पश्यामः So the same vipratisthanam and which sandhi they are actually related to sandhi and which sandhi it is and what is the nimittam. So we will see that later. But if those two letters are in the ekapada, then there will be a samhita. If there is a samhita, we should see if there is any sutram under samhita adhikara can get into that based on some nimittams. If they can get in, go and apply that sutra and make that sandhi. That's the logic we are trying to understand here. Astu. Yeah, astu. हरि ओम् हरि ओम् महोदय वयं पठितवन्तः समासे सन्धिः नित्यः इति समासकरणे सन्धिः नित्यः इति अतः बाहुल्येन समासे संहिता एव भवति वा बाहुल्येन सर्वदा संहिता एव भवति ओ अस्तु अस्तु महोदय अस्तु अस्तु अवगतं हरि ओम् नमस्ते नमस्ते महोदय क्षम्यतां तत्र क्लेशः वर्तते महोदय संहितायाम् इति एकमेव पदं सूत्रे अस्ति सूत्रत्रयमपि अस्ति खलु किमर्थं जानीमः पदार्थः कः व्याकरणं व्याख्यानं दृष्ट्वा कथं जानीमः पदार्थः कः इति सर्वत्र अर्थः समानः एव परन्तु तत्र त्रयः अधिकाराः तत्र भिन्नभिन्नस्थलेषु अष्टाध्याय्यां सन्ति किम् उच्यते महोदय पदार्थः समानः सर्वत्र अपि त्रिषु अपि अधिकारेषु पदार्थः समानः परन्तु एकत्र पाणिनिना न स्थापितः सः अधिकारः सः अधिकारः विभाजितः त्रिषु स्थलेषु सः अधिकारः वर्तते अतः त्रयः अधिकाराः इति वयं वदामः धन्यवादः अस्तु महोदय नमस्ते संहिता इत्युक्ते संहिता वयं जानीमः परन्तु किमर्थं सन्धि सन्धि इति वयम् उच्चारणं कुर्मः सन्धिप्रकरणं संहिताप्रकरणम् इति वक्तुं शक्यते खलु शक्यते परन्तु सन्धि इति अत्र लोके सन्धि इति व्यवहारः अस्ति अतः तथा उच्यते अस्तु
तत्र वस्तुतः शास्त्रे संहिताकार्यम् इत्येव उच्यते। अत्र सन्धिः इति पदस्य प्रयोगः कुत्रापि अष्टाध्यायं न दृश्यते, परन्तु संहिताकार्यम् इत्येव तस्य कार्यस्य नाम। परन्तु तत्र बाहुल्येन सन्धिकार्याणि तत्र दृश्यन्ते इति कारणे वयं सन्धिकार्यं सन्धि इत्येवं वयं वदामः लोके, परन्तु तत्र संहिताकार्यमेव भवति। अस्तु, हरि ओम् महोदय। हरि ओम् महोदय, समासे ईश इच्छा संहिता कार्यम दो वर्णों कौस्त है सब। महोदय भवतः प्रश्नः न अवगतः, पुनः एकवारं वदति वा। ईश्वर इच्छा संहिता कार्यम हेतु दो वर्ण कौ है स्थ है अकारः इकारः। हरि ओम् महोदय। अकारः इकारः द्वौ वर्णौ। अस्तु, हरि ओम्। नमस्ते महोदय। नमस्ते। तुमि कथितवान् खलु पूर्वे ई संहिता द्वयोः अक्षरयोः मध्ये एव भवति खलु। आम्। तो इन दिस एकपदे त्वमि गंता शब्दम अस्ति खलु। तो गंता मीन्स ग प्लस अ प्लस न प्लस त प्लस आ इफ वी स्प्लिट द वर्ड। तो द न एंड त बिकम्स बोथ हल, सो इट बिकम्स अ संयोग। सो हाउ विल वी नो दैट म कम्स इन बिटवीन। नो नो, यू हैव टू टेक इतर म आगच्छति वा। डोंट टेक द लास्ट फाइनल फॉर्म, टेक द इंटरमीडिएट फॉर्म गम प्लस त। So, gam, ta, so, gakara, akara, makara, takara, akara. The five letters together are in the same pada. Okay, and in that case, makara and takara, they are next to each other. So, there is a samhita there. When there is a samhita between makara and takara, then sandhikaryam comes and makara becomes nakara due to some sandhi prakriya. Then final form is ganta. The samhita, we are not talking samhita in ganta word, we are talking samhita the before that, before even we apply sandhi and produce ganta, before whatever we have the raw form, in that raw form we are actually checking whether there is a samhita. Okay, okay, dhanyavaad. Yeah, astu. Hari Om. Hari Om. Namaste, sir. Namaste. Sir, I have a question because I often get confused between samhita and sandhi. Samhita is simply the two varna coming very close. When sandhi, there is some kind of a karyam bhavati between the two letters and based on a rule. Correct. So how I understood the individual definition of each word, samhita and sandhi, but when they are together, how would I recognize what it is? This is just a padam and here there is going to be some karyam bhavati, because there are so many rules about sandhi, and immediately you don't unless there is some kind of a knowledge or some kind of a reference in front of you, we don't figure it out that there is a sandhi already happening here. So how do I recognize immediately that this is a sandhi and this is a samhita? Okay, first thing you have to remember here is we will never do in Ashtadhyayi, there is nothing called reverse engineering. So we will not take ganta and we will not go and identify the mula forms. That's not the way we do it. We always go in the forward direction. Okay, so then how do you identify whether ganta, what kind of sandhi and all? That comes with the practice, or you have to refer to books, no other option there. But in Ashtadhyayi, in the Panini Krama, it's always the one way forward direction. Yeah, Astu. Okay. Hari Om. Mahodaya. Namaste. संयोगः इत्युक्ते अत्र नियर् बै दट् लेटर्स् बट् संहिता अपि तदेव, बट्
तं परिवर्तनं भवति चेत् त संधिः इति उच्यते परन्तु संयोगः किं संहिता किं सो व्हाट इज द सूत्रं फॉर संयोग एंड व्हाट इज द सूत्रं फॉर संहिता द संज्ञाविधायकं सूत्रं तत्रति अर्थमात्र न्यूनं भवति राइट बट व्हाट इज द सूत्रं कैन यू रीड द सूत्रं फॉर संयोग ओके सूत्रम अहमेव वदामि आलोनन्त्राः संयोगः दट्स् अ सूत्रम् सो इट् सूत्रं क्लियर्ली सेस् इफ् देर् इस् अर्धमात्रा काल आर् लेस् देन् दट् बिट्वीन् टू हल्स् देन् इट् इस् संयोग इट्स् नाट् एनी टू वर्णस् आर् इफ् इट् इस् बिट्वीन् एनी टू वर्णस् देन् दट् इस् संहिता अस्तु हरि ओम् नमस्ते महोदय नमस्ते संहिता अस्ति चेत् सन्धि निश्चयेन भवितव्यम् इति नियमः नास्ति खलु नास्ति नियमः तथा नास्ति सन्धेः नियमः आवश्यकं न सि फस्ट् आफ् आल् टु अप्लै सम् सन्धि रूल् वि शुड् फार् द फस्ट् कण्डिशन् इस् वेदर् देर् इस् अ संहिता इफ् देर् इस् अ संहिता देन् ओन्ली वि गो अण्ड् अप्लै फार् द सन्धि रूल् Then the, again each sandhi will have their own nimittam and conditions. If those conditions satisfy, then we go and apply the sandhi. Otherwise, we'll skip it. So I think there is a chair. Yeah, otherwise it will be there will not be any change. I think the chair there is a message that for any sandhi, samhita should exist. Correct. Samhita is a prerequisite for any sandhi to happen. But every samhita may not result in sandhi, right? Yes, that is right. Not every samhita will have some sandhi karya. That depends on the nimitta. अस्तु क्यू इस् क्लियर्ड् आल् रैट् ऐ थिङ्क् ऐ वाण्टेड् टु टच् अप् आन् अनदर् टापिक् दर् इस् वन् मोर् फ्यू मोर् थिङ्ग्स् वि टु एक्चुलि स्टडि फार् इको एन् एच् इको एन् एच् इस् द फस्ट् विधिसूत्रम् आफ् अच् सन्धि वि विल् we need to know few more additional things before we actually start with eco energy so probably we'll stop here we need some additional time to cover those additional topics so we'll take up in the next session but we'll stop here and if there are any questions we'll talk otherwise we'll stop here and other thing here is I was talking about that abhyasas for the or abhyasa revision for the chapter 1 I think most of you have shown interest for the revision so we will most probably will have the revision in from 8 to 8:30 of each session going forward so we'll take a couple of weeks maybe 2 or 3 weeks we'll take to cover chapter 1 revision the plan that I have here is we have total 15 sutrams in first chapter so we'll take 5 sutrams for each session so we will take 5 sutrams and we'll study those 5 sutrams thoroughly by referring to online materials or you can refer to any resources of your choice we will prepare 5 sutrams thoroughly offline and during the session we come online and we try to attempt for the abhyasa so I will flash some questions from those 5 sutrams you try to attempt those questions and we'll also discuss the briefly about those sutrams as a revision and we'll discuss if there are any questions on those 5 sutrams so that's the plan I have and we'll probably complete this exercise in 3 weeks if you take 5 sutrams in each week we will complete in 3 weeks the complete revision of chapter 1 so that's the plan I have if that is okay we can even start from next week or the next week onwards so this is the first chapter where we'll take 5 sutram halantyam adarshanam lopaha upadeshe ajananasikayet tasya lopaha all 4 its sanya prakarana sutrams plus adirantena saheta so these 5 sutrams we can take up for the first abhyasa session so all 4 its sanya prakarana sutrams that is halantyam adarshanam lopaha upadeshe ajananasikayet tasya lopaha plus adirantena saheta
So this will be the first set for the first Abhyasa session. Then we will go for next five for the next one, like from Ukalo Ajraswa Dirga, from there till Mukhanasika Vachananasika. That's the second, that's for the second one. From Tulyasa Prayatnam till Subtingantam Padam, that's for the third session. Astu, Adhyadana Sankshepaha. So Pancha Sandhi Prakaranam iti vayam drashtamantaha, tatra Hal Sandhi, Haj Sandhi, Visarga Sandhi, punaha Prakriti Bhavaha, Swadhi Sandhihi evam, Pancha Sandhi Prakaranam atra bhavati. Tatra dvitiya prakarane Hal Haj Sandhihi Prakriti Bhavaha bhavati. पुनः तत्र कानि सान्धिकार्याणि भवितुमर्हन्ति इति वयं दृष्टवन्तः. आदेशः, आगमः, पुनः लोपः, प्रकृतिभावः, एवं चत्वारि कार्याणि भवितुम् अर्हन्ति. कुत्र तानि सन्धिकार्याणि भवन्ति चेत् तत्र यत्र संहिता भवति तत्र संहिताकार्याणि तानि चतुर्षु किमपि एकं वा अथवा कानिचन कार्याणि वा तत्र भवितुम् अर्हन्ति इति वयं दृष्टवन्तः. अत्र संहितायाम् इति अधिकारसूत्रं वर्तते. तत्र अयम् अधिकारः त्रिधा विभाजितः अस्ति अष्टाध्याय्यां. षष्ठाध्यायस्य प्रथमपादे तथा चतुर्थपादे, पुनः सप्त अष्टमाध्यायस्य द्वितीयपादे च संहितायाम् इति अधिकारः व्याप्नोति. पुनः अग्रे इको एनचि इति सूत्रं वयम् अग्रिमकक्षायां वयं पश्यामः. अस्तु, धन्यवादः. वयम् अग्रिमकक्षायां मेलिष्यामः.